श्री नारायण कवचम। भक्तजनों, नारायण कवच का पाठ करने से सृष्टि के समस्त कठिन से कठिन कार्य आसानी से संभव हो जाते हैं और मनुष्य किसी भी प्रकार की बाधाओं को, किसी भी प्रकार के संकट को, किसी भी प्रकार की विपत्ति को बड़ी आसानी से पार कर लेता है। आइए भगवान श्री विष्णु के चरणों में प्रणाम करते हुए श्रीमद् भागवत में वर्णित नारायण कवच का पाठ श्रवण करते हैं। राजो उवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम् भगवंस्तन्ममाख्याहि वर्मनारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृक्षते नारायणाख्यं वरमाह तदिहैकमनाः शृणुः। विश्वरूप उवाच धौताङ्घ्रिपाणिराचस्य सपवित्र उदङ्मुखः कृतस्त्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम संह्योदभय आगते देवभूतात्मकर्मभ्यो नारायणमयः पुमान् पादयोर्जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्यमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादीयकारान्तमङ्गुल्यङ्गुष्ठपर्वसु न्यसेद् हृदय ओङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये णकारं शिखया न्यसेत् वेकारं नेत्रयोर्युञ्ज्यान्यकारं सर्वसन्धिषु मकारमश्रमुद्दिश्य मन्त्रमूर्ति भवेत् बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इत्यात्मानं परं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिम् इमं मन्त्रमुदाहरेत्। ॐ हरिर्विद्यान्मम सर्वरक्षान्यस्ताङ्घ्रिपद्मः पतङ्गेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाषाण्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षति मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायाभटुवामनोऽभ्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिप्रभुः पाया नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतंशगर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वन्दष्ट्रयोन्निद्धतरो वराहः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेश कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाद्धयाननो मां पथि देवहेलनात् देवर्षिर्वयः पुरुषार्चनान्तरात् कुर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञश्च लोकाद्वताज्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः
द्वैपायनो भगवान् प्रबोधात् बुधस्तु पाखण्डगणात् प्रमादात् कल्किः कलेह कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द असङ्गवमात्तवेणुः नारायणः प्राहन उदात्तशक्तिः मध्यं दिने विष्णुहरीन्द्रपाणिः देवोपराह्न मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरोऽव्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत समन्ताद् भगवत्प्रयुक्तं दन्दग्ध्यरिसैन्यमाशु कक्षं यथा वातसखो हुताशः गदेश निस्पर्शन विस्फुलिङ्गे निष्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहोश्चूर्णय चूर्णयारीन् त्वं यातु धान् प्रथमप्रेतमात्रि पिशाच विप्रग्रह घोरदृष्टीन् नरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनूरेर्हृदयानि कम्पयन् त्वं तिग्मधारासि वरारिसैन्यम् ईशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंश चरमन् शतचन्द्रछादय द्विषामघूनां हर पापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोमच्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनस्य वाहनम् सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्च यत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षो दिक्षोर्ध्वमधः समन्तादन्तबहिर्भगवान् नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विदेश्यस्यञ्जसा येन दंशितो सुरयूथपान् एतद्वारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याध्यादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित्
कौशिको धारयन् द्विजः योगधारणया स्वांगं जहौ स मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्षिराः सबालखिल्यवचनादः थीन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच यम् इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाक्षतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। इति श्रीमद्भागवते षष्ठस्कन्धे अष्टमे अध्याये नारायणकवचं सम्पूर्णम्। भगवान विष्णु आप सबका कल्याण करें। जय सिया राम।